वसिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान् शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्भरतभद्राद्याः पारिषद्याः परश्यतं विघ्नं निघ्नन्ध्यहरं विश्वक्सेनं तमाश्रये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते देवं स्मरामि ददामि शरणं हरिं सर्वदा सर्वकार्येषु नास्तिकेशा मङ्गलं येषां हृदयोस्तु मङ्गलाय तनो हरिः लाभस्तेषां देहस्तेषां कृतस्तेषां पराभवः येषामिन्द्रे हृदयोस्तु जनार्दनः काभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्यां नमः श्री सीतारामाभ्यां नमः श्री भूनीलासमेता श्रीमद्वेङ्कटेश्वरस्वामिने नमः अनन्तगरुडविश्वक्सेनादिभक्तपरिवारेभ्यो नमः श्रीपराङ्कुशपरकाल इतिवरादि आल्वाराचार्येभ्यो नमः ॐ सर्वान् ध्यायामि आवाहयामि स्वागतं समर्पयामि रत्नसिंहासनं समर्पयामि हरिः ॐ अपराजितदेवतायै नमो नमः प्रार्थनापूर्वकनमस्कारान् समर्पयामि आजन्यप्राणानायन्य नेत्राजन्य अच्युतानन्दाय नमः गोविन्दाय नमः ॐ केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः गोविन्दाय नमः विष्णवे नमः नमाय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सुन्दरशनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः गुरुनारायणाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः श्रीकृष्णित्वा गर्भान् धारयमानः ते प्राणानायन्य आसने विनियोगः अनन्तासनाय नमः शुभे शोभने मुहूर्ते श्रीमहाविष्णुराज्ञेय प्रवर्तमानस्य अद्यब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपारे सिंहोद्वीपे भरतवर्षे लक्ष्मणभरतशत्रुघ्नहनुमत्समेत सीतारामचन्द्रस्वामिनः आलयसन्निधौ भगवन्सन्निधौ प्रभवसंवत्सराणां मध्ये श्रीविश्वावसुनाम संवत्सरे दक्षिणायने आश्वयुजमासे शुभयोगे शुभकरणे एवं गुण विशेषण विशिष्टायां शुभतिथौ अस्यां भगवत्कृपया भक्तस्य गोत्रोद्भवस्याः काश्यपदगोत्रोद्भवाय गोपालाचार्यनामधेयस्य रमादेवीनाम्नीं भारतीभजगोत्रोद्भवस्य साईराघव भगवद्गीतस्य आदितानामधेयस्याः अस्यां सहकुटुम्बस्याः आरुट्लगोत्रोद्भवाय महेन्द्ररेड्डी सरळानामधेयस्याः सहकुटुम्बस्याः उदुदोल्लगोत्रोद्भवस्य शोभानवीनरेड्डिनामधेयस्य अस्यां सहकुटुम्बस्याः ऐनोल्लगोत्रोद्भवस्याः श्रीनिवासरेड्डी सवितानामधेयस्य सहकुटुम्बस्याः कृष्णोल्लगोत्रोद्भवस्याः सविता गंगारेड्डिनामधेयस्याः अस्यां सहकुटुम्बस्याः पुलिगोटिगोत्रोद्भवाय शङ्कररेड्डी अरुणानामधेयस्याः अस्यां सहकुटुम्बस्याः वस्त्रकुलगोत्रोद्भवस्य शिवराज प्रमीलानामधेयस्याः वैनोल्लगोत्रोद्भवाय सायिलु अञ्जलिनामधेयस्य कोडोल्लगोत्रोद्भवस्याः पद्मनाभरेड्डी उर्मिलानामधेयस्याः अस्यां सहकुटुम्बस्याः मारीजरसुगोत्रोद्भवस्याः जनार्दनललितानामधेयस्याः पशुनूरुगोत्रोद्भवस्य तिरुमला रवीन्द्रनामधेयस्याः आरुट्लगोत्रोद्भवस्याः अच्युतपद्मरेड्डिनामधेयस्याः अस्यां सहकुटुम्बस्याः विष्णुगोत्रोद्भवस्य अनुसूया देवीदासनामधेयस्याः अस्यां सहकुटुम्बस्याः आरुट्लगोत्रोद्भवस्याः राजेन्द्ररेड्डी लतानामधेयस्याः अस्यां सहकुटुम्बस्याः आरिल्गोत्रोद्भवस्याः किशनराव शशिकलानामधेयस्याः सहकुटुम्बस्याः सुवर्णगोत्रोद्भवस्याः नरसय्यनामधेयस्य सुपर्णनामधेयस्याः सुपर्णसुगोत्रोद्भवस्याः वेङ्कटस्वामी वीणानामधेयस्याः सहकुटुम्बस्याः आरुट्लगोत्रोद्भवस्य सत्यंरेड्डी लक्ष्मीनामधेयस्याः सहकुटुम्बस्याः आरुट्लगोत्रोद्भवाय वेङ्कटेश्वररेड्डिनामधेयस्य वनजानामधेयस्याः सहकुटुम्बस्याः ऐनालगोत्रोद्भवस्याः तिरुपतिरेड्डिनामधेयस्याः ज्योत्स्नानामधेयस्याः सहकुटुम्बस्याः पश्चिमोल्लगोत्रोद्भवस्य पृथ्वीरेड्डी भूलक्ष्मीनामधेयस्याः सहकुटुम्बस्याः नामधेयस्याः स्वरूपानामधेयस्याः सहकुटुम्बस्याः नागमल्लिगोत्रोद्भवस्य काशीनाथनामधेयस्य कमीरानामधेयस्य सहकुटुम्बस्य वस्तुलगोत्रोद्भवस्य गङ्गाधरनामधेयस्य सहकुटुम्बस्याः
उक्कुनोल गोत्रोद्भवस्याः प्रकाशरेड्डी नामधेयस्य रजितारेड्डी नामधेयस्याः सह कुटुम्बस्याः कल्याण् गोत्रोद्भवस्य इन्दिरादेवी नामधेयस्याः सह कुटुम्बस्याः पालनूल गोत्रोद्भवस्याः श्रीनिवास पद्मा नामधेयस्याः सह कुटुम्बस्याः कुशलुषु गोत्रोद्भवस्य नरसय्य देवकी नामधेयस्याः सह कुटुम्बस्याः पडेशल गोत्रोद्भवस्य नरसय्य नामधेयस्य लता नामधेयस्याः कौंडिन्य गोत्रोद्भवस्य एल्लागौड नामधेयस्याः सह कुटुम्बस्याः नाना गोत्रोद्भवस्याः नाना नामधेयस्याः अस्माकं सह कुटुम्बानां क्षेम स्थैर्य अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष आध्यात्मिक आदिदैविक आदिभौतिक तापत्रय निवारणार्थं महालक्ष्मी अनुग्रह फल सिद्ध्यर्थं विजयदशमी दिवसे करिष्ये इति अक्षतानि विसृज्य कलशे गन्धपुष्पक्षतानि निक्षिप्य ओम हरिः ओम वृद्धात्मा जीवनोराधान विषावर्धयन्तः हरिः ओम आकलशे शुधावते पवित्रे परिशिष्यते उक्ते रक्ष्मीति वर्तते कलशे गन्धपुष्पक्षता इमं हे वरहृदीयवामध्यातमुडियत्वमश्रुरातके वरुणाय नमो नमः आर्द्रां पुष्करणीं पुष्टीं सुवर्णां हेममालिनीं सूर्यां हिरण्महीं लक्ष्मीं ध्यातवेदो मावः आरिद्रादिकुम्भविलेपनं समर्पयामि पुष्पैश्च पूजयामि आयने ते परायणे धूर्वारोहान्त पुष्कणीः राजस्य पुण्डरीकानि समुत्थगरे आयने देवरायने धूर्वारोहान् पुष्कणीः रामापो सम्भ्राढाप विराढापस्वराढापो चन्धागुश्रापो यजोगुश्रापो सत्यमाप सर्वदेवता आपो ब्रह्मपूर्वस्वरों कलशौदकेन पूजाद्रव्यान्तमां प्राजापत्यं पवित्रं शितोऽध्यायमिरन्मयं पूतब्रह्मपुरीमहे योग्यता सिंहोरविश्रावं पुनः हरिः ओम् वृद्धास्माभ्यै सोमसद्ध्या मित्रं धेयो मित्रधेयन्नोऽस्तु वनूराधानविशावर्धयन्तः शतं जीवेम शतदृष्टवीराः तेन सेवा पवित्रेण आत्मानां प्रदेशजातेन सहस्रधारेण पावमान्यापनं कुमार राजापत्यं पवित्रं शतोऽध्यायमिरन्मयम् विश्वक्सेनां यदाहवे तत्पुरुषाय विद्महे वेत्रहस्ताय धीमहि तन्नः श्रान्तप्रचोदयात् सपरिवाराय श्रीमते विश्वक्सेनाय नमः सुप्रीता सुप्रसन्ना वरदा भवतु ओं भूः विश्वक्सेनमावाहयामि ओं भुवः विश्वक्सेनमावाहयामि ओं सुवः विश्वक्सेनमावाहयामि ओं भूर्भुवस्वः विश्वक्सेनमावाहयामि हरिः ओं सपरिवाराय श्रीमते विश्वक्सेनाय नमः अर्घ्यं समर्पयामि पाद्यं समर्पयामि आचमनीयानि समर्पयामि पंचामृतस्नान शुद्धोदकस्नानं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः कुङ्कुमादिलेपनं समर्पयामि हरिः ओं आरिद्रादिकुङ्कुमविलेपनं समर्पयामि आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्महीं लक्ष्मीं ध्यातवेदो मावः आरिद्रादिकुङ्कुमविलेपनं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि आयनेते परायणे धूर्वारोहान्त पुष्पिणीः राद्दश्च पुण्डरीकानि समुद्रस्य गृह इमे नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि याः फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगं हसः हविनङ्ग्रहान् स्वाहा प्रोक्ष परिशिष्य धावनप्लावनशोषणसुरविमुद्धानि प्रदर्श हविनङ्ग्रहान् स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृतमस्तु अमृतोऽपिधानमसि ताम्बूलं समर्पयामि ताम्बूलार्तेन अक्षतानि समर्पयामि मङ्गलमहानीराजनं समर्पयामि हरिः ओम्
मानोयुगुंसे जातवेदो गामश्वं पुरुषं जगदो अभिपृतज्ञागहि श्रियमा परिपातयाः जलेन प्रोक्षा पुष्पैश्च वन्दनं मङ्गलमः नीराजनं समर्पयामि हरिः ओं जय बोलो विश्वक्सेन भगवान् की सपरिवाराय श्रीमते विश्वक्सेनः सुप्रीता सुप्रसन्ना वरदा भवतु आधौ निर्विघ्नेन प्रथमतः यज्ञेन यज्ञमेन देवास्तानि धर्मार्धमान्या सन्देहनाकं महिमानः सन्देत्र पूर्वे साध्या सन्ति देवाः आधौ रक्षासूत्रान् च कर्म करिष्यामि जितन्ते पुण्डरीकाक्ष नमस्ते विश्वभावना नमस्ते ऋषिकेश महापुरुषपूर्वजाः हरिः ओम् ओम श्रीं श्रिये नमः भगवता श्रीवत्सात् श्रीमावाक्या नित्यनिरोधिनी श्रीमकल्याणगुणशालिनी विष्णुनन्दिनी हरिः ओं श्रीं श्रिये नमः आवाहयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आचमनीयानि समर्पयामि पञ्चामृतस्नानशुद्धोदकस्नानशुद्धाचमनीयानि समर्पयामि सपरिवारा श्रीमते विश्वा आरिद्रादिकुङ्कुमविलेपनं समर्पयामि ओं श्रीं श्रिये नमः आरिद्रादिकुङ्कुमविलेपनं समर्पयामि पुष्पैश्च पूजयामि आयनेते परायणे पूर्वारोहान्त पुष्पिनीः प्रातश्च पुण्डरीकानि समुद्रस्य गृहैमे नानाविध परिमलपत्रपुष्पाक्षतानि समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि धूपदीपान्तरं शुद्धाचमनीयान् समर्पयामि फलनैवेद्यं निवेदयामि याः फलिनेर्यः फला पुष्पायाश्च पुष्पिनीः बृहस्पति प्रसूता स्थानो मञ्चं त्वगुंहसः हमिदं गृहाण स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृतमस्तु अमृतो पिधानमसि ताम्बूलं समर्पयामि ताम्बूलार्तेन अक्षतानि समर्पयामि मङ्गलमः नीराजनं समर्पयामि लक्ष्मीचरणलाक्षाङ्कसाक्षी श्रियस्तवक्षसे क्षेमं कराय सर्वेषां श्रीरङ्गेशाय मङ्गलं जलेन प्रोक्षा पुष्पैश्च वन्दनं मङ्गलमः नीराजनं समर्पयामि सीतारामचन्द्रस्वामी गोविन्दा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरिः ओं बृहस्य नक्षत्रबुद्धिवरिष्ठयं विष्णुबहुदोषमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सकरेण रक्षाः रक्षाबन्धन अयं मुहूर्तः सुमुहूर्तो अस्तु पुनः स्वस्त्यभिमानुषेभ्यः ऊर्ध्वं विगातु भेषजं शं नो अस्तु द्विपदैः शं चतुष्पथे ॐ शान्तिः सहस्रवीरशा पुरुषः सहस्राक्षा सहस्रपात् स भूमिं विश्वतो ऋत्वा अध्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्विदन्येनातिरोहति एतावानस्य महिमा अतोऽध्यायागोश्च पूरुषः पादोः शयः भवात्मनः शासनानशनेऽभि तस्मात् विराधयायत विराधोऽधे पूरुषः दधातो अत्यरिष्यत पश्चाद्भूमि वसन्तो अस्य सीदाच्यं ग्रीष्माभ्यादिनवर्यः श्रीभक्तस्तमुदकृतोः नीरायज्ञं गम्भाना अभद्रं पुरुषं भवेत्तैरापवस्त्रतः येन देवा अयजन्त साध्यार्षुष्टये तस्मात् विघ्नविघ्निरे पुण्यान्मभिविघ्निरे तस्मात् सारागायामयः यद्गुरुमन्यनरुः सतिधाकल्पयन् मुखं किमस्य कौबाहो सावूरोपाधा बाहोराधन्यस्तुतः ऋषिभिः तिरस्कृत्य सावित्रमर्तिः
बाह्यान्धकार विगदङ्कार भूम्ना स्वधाम्ना धूकर्धूरगर्जद्विपुदरिपुवधूकण्ठवैकल्यकल्या ज्वाला जाज्वल्यमाना वितरतु भवतां इप्सया भीप्सितानि सौदर्शनाय नमः। मध्ये सौदर्शनमावाहयामि परुषे कट्नमावाहयामि इति आयुधदेवताभ्यो नमो नमः। अर्घ्यपाध्याचमनियं समर्पयामि। ॐ शन्नो देवीर्विष्ठया आपोः भवन्तु पीतये शम्यो रविस्रावन्तु नः। हरिः ॐ आर्द्रादिकुङ्कुमविलेपनं समर्पयामि। आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो नमामः। त्वामावाह जातवेदो लक्ष्मीर्मुनपधामिनीम् इति परुषे सुदर्शनाय नमः। चक्राय नमः। ज्वालाचक्राय नमः। चक्राय नमः। सुदर्शनाय नमः। नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि। धूपमाग्रापयामि। दीपं दर्शयामि। धूपदीपान्तरं शुद्धाचमनीयं समर्पयामि। फलनैवेद्यं निवेदयामि। प्रोक्ष परिशिष्य भावनप्लावनशोषणसुरविमुद्राणि प्रदर्श अंहमिनङ्ग्रहाण स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृतमस्तु अमृतो विधानमसि। ताम्बूलं समर्पयामि। ताम्बूलार्तेन अक्षतानि समर्पयामि। मङ्गलमहानीराजनं समर्पयामि। हरिवेदोगामश्वं पुरुषं जगदु अभिवृतज्ञागहि श्रियमा परिपातया। जलेन प्रोक्ष पुष्पैश्च वन्दनं मङ्गलमहानीराजनं दर्शयामि। नमस्करोमि। जय बोलो सुदर्शन भगवान की। सपरिवारा श्रीमते सुदर्शनाः सुप्रीता सुप्रसन्न वरदा भवती रङ्गरामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धैवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरहिजां वन्दे मुकुन्दप्रियां। शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्नम सर्वदा। उल्लासपल्लवितपालितसप्तलोके निर्वाहगोरकितनेमकटाक्षलीलां श्रीरङ्गहर्म्यातुलमङ्गलधीपरेवां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। अश्वत्थवृक्षदेवताभ्यो नमो नमः। वृक्षे अपराजितदेवतायै नमः। अपराजितदेवताम् आवाहयामि स्थापयामि पूजयामि ध्यायामि ध्यानं समर्पयामि। आवाहयामि आसनं समर्पयामि रत्नसिंहासनं समर्पयामि। हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोममावह। त्वामावाह जातवेदो लक्ष्मीरमुनपगामिनीं यस्यां हिरण्यं विन्धेयं गामश्वं पुरुषानहम्। अश्वपूर्वामृतमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवी पप्पये श्रीर्मादेवी दुषतां तां सोऽस्मितामिरण्यप्राकारां मार्ध्वाञ्जलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थिताम्। आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। त्वामावाह जातवेदो लक्ष्मीर्मुनपगामिनीं यस्यां हिरण्यं प्राभूतं गावोद योऽश्वानुविन्धेयं पुरुषानहं। यशसे प्रयतो भूत्वा विहुयादाद्यमन्वहं प्रियः पञ्चदशस्तं च श्रीकामस्य कृतं भजेत्। ॐ प्रकृत्यै नमः। ॐ विकृत्यै नमः। ॐ विद्यायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ श्रद्धायै नमः। ॐ विभूत्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाचे नमः। ॐ पद्मायै नमः। ॐ हृते नमः। ॐ स्वाहायै नमः। ॐ सुधायै नमः। ॐ हिरण्मये नमः। ॐ नित्यपुष्ठायै नमः। ॐ विभावर्ये नमः। ॐ धित्यै नमः। ॐ दीप्तायै नमः। ॐ वसुधायै नमः। वसुधारिण्ये नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ क्षीरोदसम्भवायै नमः। अनुग्रहपरायै नमः। वृद्धये नमः। अनघायै नमः। हरिवल्लभायै नमः। भुवनेश्वर्यै नमः। नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि। आयने ते परायणे धूर्वारोहान्तु पुष्पिनि साद्दश्य पुण्डरीकानि समुद्रस्य गुहयिमे।
पुष्पायाश्च पुष्पिनीः बृहस्पति प्रसूता स्थानमञ्चन्द्वगं हसः पूर्वस्वहमित्रीपदाधारयन् आदयो माध्यं समर्पयामि आवपुरं द्वे भूता पुनात्मां पुनः ब्रह्मणा ब्रह्मभूता पुनात्मान् मुखे आजमध्यं समर्पयामि मोक्ष परिशिष्य आवनप्लावनशोधनपुरविमुद्धानपदश्च अहं हमिदङ्ग्रहाण स्वाहा ॐ देवसत्त्वावतलेशोर्वाभ्यां पूष्णो स्वाहाभ्यां यादते मध्ये मध्ये पानीयं समर्पयामि अमृतमस्तु अमृतो पिधानमसि हस्तप्रक्षान् समर्पयामि पादप्रक्षान् समर्पयामि मुखे आचमनीयानि समर्पयामि मङ्गलमहानीराजनं समर्पयामि लक्ष्मीचरणराक्षां कदाक्षे त्रिहस्तवक्षसे हेमङ्कराय दर्वेषां श्रीरङ्गेशाय मङ्गलं प्रियकान्ताय कल्याणहेर्जहेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं मंगलं कौशलेन्द्राय महनीयगुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं मङ्गलाशासनपरे मदाचार्य पुरोगमै सर्वैश्च पूर्वैराचार्यै सत्स्रोताय सुमङ्गलम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेवी विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ भागवताय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्र प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुः प्रचोदयात् तत्पुरुषाय विद्महे हिरण्यवक्षाय धीमहि तन्नो गरुड प्रचोदयात् हरिः ॐ सौधर्षणयुज्जिहान ऋषिविधितिरस्कृत्य सावित्रमर्चिः बाह्या बाह्यान्धकार जगदङ्कार भूम्ना स्वधाम्ना भोक्तर्भो दूरगर्ध विपुदरिपुवधूकण्डवैकल्यकल्या ज्वालाघाध्वर्यमाना वितरतु भवतां वीक्षयाभिक्तानि नवो नवो भवति ध्यायमानोन्नाः केतुषसामेत्यग्रेः भागं देवेभ्यो विदधायन् प्राचन्द्रमाः स्थिरते स्थिरते दीर्घमायुः शतमानं भवतु शतमनन्तं भवतु शतमैश्वर्यं भवतु शतं शतं दीर्घमायुः
దసరా నవరాత్రులు సందర్భంగా ఈరోజు విజయదశమి పురస్కరించుకొని మా ఇందూరు నగరంలోని సుభాష్ నగర్లో గల రామాలయంలో ఈరోజు జమ్మి చెట్టుకి పూజ చేయడం జరిగింది. ఆ చెట్టుకి పర్మిషన్ తీసుకొని మేము ఇప్పుడు చెట్టు కొమ్మలు తీసుకొని సాయంత్రం మళ్ళీ పూజ చేసి అప్పుడు అందరికీ జమ్మి చెట్టు ఆకులందరికీ వితరణ చేస్తారు బంగారాన్ని. సో ఆ విధంగా ఇప్పుడు మేము పూజ చేయడం జరిగింది. అందరికీ నా యొక్క దసరా శుభాకాంక్షలు.